Gurupyo Namaha. Welcome to your Divine Prayers channel. Learn chanting Sanskrit sloka with ease. The link for the previous parts is given in the description box. Today we will chant Dhruva Krut Bhagavat Stuti. Chanting the Dhruva Stuti, a 12-verse hymn from the Srimad Bhagavatam, grants immense spiritual benefits like divine vitality, control over senses, liberation, wealth, and self-realization by invoking Lord Vishnu's grace, awakening consciousness, removing obstacles, and ensuring one's desires align with the divine, leading to unshakable focus on God. It's believed to grant the power to overcome negativity, achieving inner peace, and attain the highest spiritual goals, making the devotee unshakable in devotion. Te na smarantya titaram priyamisa martyam ye chanvadaha sutta suhudgruha vitta dharaha ye tvapcha nabha bhavadiya padara vinda saugandhya lubdha hrudayeshu kruta प्रसङ्गाः ते न स्मरन्त्यतितरां प्रियमीश मर्त्यं ये चान्वदः सुत सुहृद्गृह वित्त धाराः ये त्वच्च नाभ भवदीय पदार विन्द सौगन्ध्य लुब्धहृदयेषु कृत प्रसङ्गाः तेन स्मरन्त्यतितरां प्रियमीसमर्त्यं ये चान्वदः श्रुतसुहृद्गृहवित्तदाराः ये त्वब्जनाभवदीयपदारविन्द सौगन्ध्यलुब्धहृदयेषु कृतप्रसङ्गाः त्र्यङ्नगद्विज सरीसृप देव दैत्य मर्त्यादिभिः परिचितं सद्विशेषं रूपं स्तविष्टमज ते महदाद्यनेकं नातः परं परम वेद्मि न यत्र वादः त्र्यङ्नगद्विज सरीसृप देव दैत्य मर्त्यादिभिः परिचितं सद्विशेषं रूपं स्तविष्टमज ते महदाद्यनेकं नातः परं परम वेद्मि न यत्र वादः त्र्यङ्नगद्विजसरीसृपदेवदैत्य मर्त्यादिभिः परिचितं सदसद्विशेषं रूपं स्तविष्टमजते महदाद्यनेकं नातः परं परमवेद्मि न यत्र वादः कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगनन्त सख स्तदङ्के यन्नाभि सिन्दुरुह काञ्चन लोकपद्म गर्भे द्युमान् भगवते प्रणतोऽस्मि तस्मै कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगनन्त सख स्तदङ्के यन्नाभि सिन्दुरुह काञ्चन लोकपद्म गर्भे द्युमान् भगवते प्रणतोऽस्मि
तस्मै कल्पान्त एतदखिलं जठरेण गृह्णन् शेते पुमान् स्वदृगनन्तसकस्तदङ्के यन्नाभिसिन्धुरुह काञ्चनलोकपद्म गर्भे द्युमान् भगवते प्रणतोऽस्मि तस्मै त्वं नित्यमुक्त परिशुद्ध विबुद्ध आत्मा कूटस्थ आदि पुरुषो भगवांस्त्र्यधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टा स्थिता वदिमखो व्यतिरिक्त आसे त्वं नित्यमुक्त परिशुद्ध विबुद्ध आत्मा कूटस्थ आदि पुरुषो भगवांस्त्र्यधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टा स्थिता वदिमखो व्यतिरिक्त आसे त्वं नित्यमुक्तपरिशुद्धविबुद्ध आत्मा कूटस्थ आदिपुरुषो भगवांस्त्र्यधीशः यद्बुद्ध्यवस्थितिमखण्डितया स्वदृष्ट्या द्रष्टा स्थिता वदिमखो व्यतिरिक्त आसे यस्मिन् विरुद्ध गतयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमानन्दमात्रमविकारमहं प्रपद्ये यस्मिन् विरुद्ध गतयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमानन्दमात्रमविकारमहं प्रपद्ये यस्मिन् विरुद्ध गतयो ह्यनिशं पतन्ति विद्यादयो विविधशक्तय आनुपूर्व्यात् तद्ब्रह्म विश्वभवमेकमनन्तमाद्यमानन्दमात्रमविकारमहं प्रपद्ये सत्याशिषो हि भगवंस्तव पादपद्ममासीस्ततानुभजतः पुरुषार्थमूर्तेः अप्येव मर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान् सत्याशिषो हि भगवंस्तव पादपद्ममासीस्ततानुभजतः पुरुषार्थमूर्तेः अप्येव मर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान् सत्याशिषो हि भगवंस्तव पादपद्ममासीस्ततानुभजतः पुरुषार्थमूर्तेः अप्येव मर्य भगवान् परिपाति दीनान् वाश्रेव वत्सकमनुग्रहकातरोऽस्मान् इति श्रीमद्भागवत महापुराणे चतुर्थः स्कन्धे नवमोऽध्याये ध्रुवकृत
भगवत्स्तुतिः इति श्रीमद्भागवतमहापुराणे चतुर्थः स्कन्धे नवमोऽध्याये ध्रुवकृतभगवत्स्तुतिः यदक्षरपदभ्रष्टं मात्राहीनं तु यत् भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दु मात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.